अनन्तसंसारसमुद्रतार नौकायिताभ्यां गुरुभक्तिताभ्यां वैराग्यसाम्राजः पूजनाभ्यां नमो नमः श्रीगुरुपादुकाभ्याम् हरित्ववाराशिनिशागराभ्यां दुर्भाग्यदावाङ्गुलमालिकाभ्यां दूरीकृतानां रविपातिताभ्यां नमो नमः श्रीगुरुपादुकाभ्याम् यथाययो श्रीपतितां समीय कदाचिदप्याशु नरेन्द्रवर्य मूकाश्च वाचस्पतितां हिताभ्यां नमो नमः श्रीगुरुपादुकाभ्यां नालीकनिकाशपदाहृदाभ्यां नानाविमोहादिनिवारिकाभ्यां नमः जनाभीष्टप्रदाभ्यां नमो नमः श्रीगुरुपादुकाभ्याम् कृपालिमौलिरजरत्नकान्ति सरिद्विराजशगन्यकाभ्यां नृपद्वनाभ्यां नतलोकपङ्क्तेः नमो नमः श्रीगुरुपादुकाभ्याम् आपातकारार्कपरं पराभ्यां तापात्रयाहि पृथगेश्वराभ्यां ध्यानाभिसंशोषणवाडवाभ्यां नमो नमः श्रीगुरुपादुकाभ्याम् समाधिषट्कप्रदवैभवाभ्यां समाधिदानव्रतदीक्षिताभ्यां रमानवाङ्घ्रिस्थिरमर्पिताभ्यां नमो नमः श्रीगुरुपादुकाभ्याम् स्वच्छपराणामखिलेष्टताभ्यां स्वाहा सहायक्षदुरन्तराभ्यां स्वान्ताच भावप्रणपूजनाभ्यां नमो नमः श्रीगुरुपादुकाभ्याम् मानिसर्पव्रजगारुणाभ्यां विवेकवैराग्यनिधि प्रदाभ्यां बोधप्रदाभ्यां कृतमोक्षताभ्यां नमो नमः श्रीगुरुपादुकाभ्याम् अनन्तसंसारसमुद्रतार नौकायिताभ्यां गुरुभक्तिताभ्यां वैराग्यसाम्राजः पूजनाभ्यां नमो नमः श्रीगुरुपादुकाभ्याम् कवित्ववाराशिनिशागराभ्यां दौर्भाग्यदावाङ्गुलमालिकाभ्यां दूरीकृतानां प्रविपातिताभ्यां नमो नमः श्रीगुरुपादुकाभ्याम् तथाययो श्रीपतितां समीय कदाचिदप्याशु नरेन्द्रवर्य मूकाश्च वाचस्पतितां हिताभ्यां नमो नमः श्रीगुरुपादुकाभ्याम् नीकनीकाशपदाहृताभ्यां नानाविमोहादिनिवारिकाभ्यां नमः जनाभीष्टप्रदाभ्यां नमो नमः श्रीगुरुपादुकाभ्याम् कृपालिमौलिरजरत्नकान्ति सरिद्विराजशगन्यकाभ्यां
कृपन्वदाम्यां नतलोकपन्तेः नमो नमः श्रीगुरुपादुकाभ्यां पापान्धकारार्कपरं पराम्यां तापत्रयाहीन्द्रखगेश्वराभ्यां ज्ञान्यातिसंशोषणवाडवाम्यां नमो नमः श्रीगुरुपादुकाभ्यां समाधिषट्कप्रदवैभवाम्यां समाधिदानव्रतदीक्षिताभ्यां नमानवाङ्ग्रे स्थिरभक्तिताभ्यां नमो नमः श्रीगुरुपादुकाभ्यां स्वच्छपराणामखिलेष्टताभ्यां स्वाहा सहायाक्षदुरन्तराम्यां स्वान्ता च भावप्रदपूजनाभ्यां नमो नमः श्रीगुरुपादुकाभ्यां कामादिसर्पाव्रजगारुडाभ्यां विवेकवैराग्यनिधि प्रदाभ्यां बोधप्रदाभ्यां धृतमोक्षताभ्यां नमो नमः श्रीगुरुपादुकाभ्यां अनन्तसंसारसमुद्रतार नौकायिताभ्यां गुरुभक्तिताभ्यां वैराग्यसाम्राज्ञः पूजनाभ्यां नमो नमः श्रीगुरुपादुकाभ्यां हरित्ववाराक्षिनिशाकराभ्यां दुर्भाग्यदावां बुधमालिकाभ्यां दूरीकृतानुप्रविपातिताभ्यां नमो नमः श्रीगुरुपादुकाभ्यां तथाययो श्रीपतितां समीयो कदाचिदप्याशु धरेन्द्रवर्य मूकाश्च वाचस्पतितां हिताभ्यां नमो नमः श्रीगुरुपादुकाभ्यां कनीकाशपदा हृदाभ्यां नानाविमोहादिनिवारिकाभ्यां नमो जनाभीष्टतिप्रदाभ्यां नमो नमः श्रीगुरुपादुकाभ्यां आर्यमौलिव्रजरत्नकान्ति सरिद्विराजनशकन्यकाभ्यां नृपन्वदाभ्यां नतलोकपन्तेः नमो नमः श्रीगुरुपादुकाभ्यां पापान्धकारार्कपरं पराम्यां तापत्रयाहीन्द्रखगेश्वराभ्यां ज्ञान्यातिसंशोषणवाडवाम्यां नमो नमः श्रीगुरुपादुकाभ्यां समाधिषट्कप्रदवैभवाभ्यां समाधिदानव्रतदीक्षिताभ्यां नमानवाङ्ग्रे स्थिरभक्तिताभ्यां नमो नमः श्रीगुरुपादुकाभ्यां स्वच्छपराणामखिलेष्टताभ्यां स्वाहा सहायाक्षदुरन्तराभ्यां स्वान्ता च भावप्रदपूजनाभ्यां नमः श्रीगुरुपादुकाभ्यां कामादिसर्पाव्रजगारुडाभ्यां विवेकवैराग्यनिधि प्रदाभ्यां बोधप्रदाभ्यां कृतमोक्षताभ्यां नमो नमः श्रीगुरुपादुकाभ्यां ॐ
नमो नमः श्रीगुरुपादुकाभ्याम्